अथ चत्वारिंशोऽध्यायः। सिंहराशेः मघानक्षत्रस्य प्रथमचरणम्। शिव उवाच पुरा देवी शुभं ख्यातं पुरं मङ्गलनामकं तत्र वैश्योऽवसत्येको धनधान्यसमन्वितः तस्य नाम समाख्यातं मङ्गलं देवी वैशुभं तस्य पत्नी विशालाक्षी सुन्दरी सुखदायिनी विष्णु भक्तिरतो नित्यं गुरुब्राह्मण सेवकः आचार्ये नियतः शान्तः क्रय विक्रय तत्परः एकदा तु गृहे विप्रो मित्रं तस्य समागतम् आदरं बहुधा कृत्वा भोजयामास शास्त्रतः स्वर्णदानं ततो लक्षं मुद्राणां ततः प्रिये दत्तं वैश्येन भो देवी ब्राह्मणाय स्वशान्तये ब्राह्मणेन हि तत्सर्वं स्थापितं तस्य वैगृहे गतो अत तीर्थयात्रायां वाराणस्यां वरानने तस्य मृत्युरभूदेवी काश्यां चैव स्वकर्मतः बहुकाले गते देवी वैश्यो दारिद्र्यपीडितः पुत्रदारैश्च संयुक्तः तस्य द्रव्यं तदा प्रिये भुक्तं सर्वं ततो देवी स्वदत्तं चैव पुण्यदम् वृद्धत्वे च पुनर्जातं तस्य मृत्युरभूत् किल अयोध्यायां महातीर्थे स्वर्गवासस्ततोऽभवत् बहुवर्षसहस्राणि विष्णुलोकं वरानने भुक्त्वा बहुविधं पुण्यं क्षये सति तदा नघे मृत्युलोके भवन् जन्म धनधान्यसमन्वितः विष्णुपूजारतो नित्यं ब्राह्मणेषु च भक्तिवान् मित्रद्रव्यं स्वयं दत्तं भुक्तं तेन ततः प्रिये पुत्रोत्पत्तिः प्रथमतः तस्य वै मरणं भवेत् पुनः पुत्रो न जायते काकवन्ध्या ततः प्रिये शरीरे खपवातादि रोगाश्च विविधास्तथा प्रौढत्वं च तदा तस्य जायते नात्र संशयः तत्पापशमनार्थं च पुण्यं शृणु वरानने षडंश च ततो दानं ब्राह्मणाय वरानने गायत्री मन्त्रजाप्यं च लक्षमेकं प्रयत्नतः हवनं विधिवत् कुर्यात् तर्पणं मार्जनं तथा गामेकां कपिलां दद्यात् स्वर्णशृङ्गी सहाम्बरां दद्यात् प्रयत्नतो देवी ब्राह्मणाय महात्मने तिलधेनुं ततो दद्यात् पात्रं वस्त्रं तथा प्रिये हरिवंशस्य श्रवणं दम्पतीभ्यां च भक्तितः एवं कृते ततो देवी पुनः पुत्रः प्रजायते रोगा सर्वे क्षयं यान्ति नात्र कार्या विचारणा इति 40ोऽध्यायः।